अथ दुर्गा सप्तशती पंचमोऽध्यायः विनियोगः। ओम अस्य श्री उत्तर चैत्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमा शक्तिः ब्राह्मरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं श्री महासरस्वती प्रीत्यर्थे उत्तर चरित्र पाठे योगः ध्यानम्। ओम घंटास्तूलहलानि शंखमुसले चक्रं धनुस्सायकं हस्ताद्यदधते घनान्तविलसत् सीतांसुतुल्यप्रभा गौरीदेहसमुद्भवान् त्रिजगता माधारभूतां महा पूर्वा मात्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनी। ओम क्लीम ऋषुरुवाचा ओम पुरा शुंभनि शुंभाभ्याम असुराणां सचीपतेः त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् तावेव सूर्यतां तद्वदधिकारं तथेन्दवम् कौबेरमथयाम्यं च चक्राते वरुणस्य च तावेव पवनर्धिं च चक्रत्तुर्वह्निकर्म च ततो देवा विनिर्भूता भ्रष्टराज्याः पराजिताः ऋताधिकाराश्रितसास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्य प्राराजिताम् तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतान्नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जगमुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नियतां प्रणतास्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्ये प्रणतां वृद्धे सिद्धे कुर्मो नमो नमः नैऋत्ये भोवृतां लक्ष्मी सर्वायै ते नमो नमः दुर्गायै दुर्गापारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्न्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणाम् अधिष्ठात्रे भूतानां च कुक्षिलेषु च या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः चिद्रूपेण या कृत्स्नामेतद्व्याप्या स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुता सुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिने सुसेविता अरो दुषारा शुभये दुरेश्वरि शुभानि भद्राण्य विनिहन्तु चापदः यासां व्रतं चोद्यत दैत्यतापितैरश्माभिरीशा च सुरैर्नमस्यते या च स्मिता तत्क्षणमेव हन्ति नः सर्वपदो भक्तिविनम्रमूर्तिभिः ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती
स्नातुमव्याययौतो ये जाह्नव्यानृपनन्दना सा ब्रवेत्तां सुरां सुभ्युर्भवद्भिस्तूयतेऽत्रका शरीरकोशतश्चास्या समुद्भूता ब्रवीक्षिवा स्तोत्रं ममैतत्क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यत्तस्याः पार्वत्या निःश्रिताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरम् ददर्श चण्डो मुण्डस्सा भृत्यो शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता अतीव स मनोहरा काप्यास्तेऽस्ति महाराज भाषयन्ति हिमाचलम् नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमम् ज्ञायतां काव्यसौ देवी गृह्यतां चासुरेश्वरा स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्पृशा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजास्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतश्रमानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैश्रवाहयः विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदा चिद्वे द्विषोद्भुतम् निदरेश महापद्य समानीतो धनेश्वरात् किञ्जल्किनीं ददौ चाभ्यर्मालामम्लानपङ्कजां कत्रन्द्रे वारुणङ्गेः काञ्चनस्रावतिष्ठति तथायं चन्दनवरो यः पुरासीत् प्रजायते मृत्योरुत्कान्तिदा नाम शक्तिरीश त्वया हृता पाशस्सलिरराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजातस्य समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यामग्निशौचेश्च वाससी एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वयास्माकं न गृह्यते ऋषिरुवाच निसंयेति वचः शुम्भः स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महाशुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशे दिशोभने सा देवी तां ततः प्राह सुलक्षणयं मधुरया गिरा दूतौ वाच देवी दैत्येश्वरशुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन तत्स्वकाशमिहागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिल दैत्यारिशयदाः शृणुष्व तत मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानां सर्वानुपश्नामि पृथक् पृथक्
त्रैलोक्येवररत्नानि मम शान्यशेषतः तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनम् क्षीरोदमथनोद्भूतामश्वरत्नं ममामरैः उच्चैस्रवससंज्ञं तत्प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतान् त्वां देवि लोके मन्यामहे वयम् सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयम् मां वा ममानुजं वापि निशुम्भमुरुविक्रमम् भजत्वं चञ्चलापाङ्गिरत्नभूता शिवय्यतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्त्वा सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्राय इदं धार्यते जगत् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितम् त्रैलोक्याधिपतिस्वम्भो निशुम्भश्चापितादृतः किं त्वत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथम् श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो माञ्जयति सङ्ग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके शमे भरता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किञ्च ऋणेणात्र पाणिं गृह्णातु मे लघु दूतो वाच अवलिप्तासि मैवं त्वं देवि ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमास्तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवानवयुधि तिष्ठन्ति सम्मुखे देवी किं पुनस्त्री त्वमेकिका इन्द्राद्या सकला देवास्तस्थुर्येषान्न संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रयास्यसि सम्मुखम् सात्वं गच्छमयोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षणनिर्धूतगौरवामाहागमिष्यसि देव्युवाच एवमेतद्बलिशुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा षत्वं गच्छमयोक्तं ते यदेतत्सर्वमादृतः तदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु तत् ॐ जय जय श्री मार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये सत्या सन्तु मम कामा श्रीजगदम्बार्पणमस्तु।